करुणारससागर कलावती कलालापा कान्ता कादम्बरी प्रिया वरदा वामनयना वारुणी मदविह्वला विश्वादिका वेदवेद्या विद्याचलनिवासिनी विधात्री वेदजननी विष्णुमाया विलासिनी क्षेत्रस्वरूपा क्षेत्रश्री क्षेत्रक्षेत्रज्ञपालिनी क्षयवृद्धि विनिर्मुक्ता क्षेत्रपाला समर्चिता विजया विमला वन्द्या वन्दारुजनवज्जला वाग्वादिनी वामकेशी वह्निमण्डलवासिनी भक्तिमत्कल्पललिता पशुपाशा विमोचनी संवृताशेषपाषण्डा सदाचारा प्रवर्तिका तापत्रयाग्निसन्तप्ता समल्लादनचन्द्रिका तरुणी तापसाराध्या तनुमध्या तमोपहा चितिस्थलक्षलक्ष्याद्या चिदेकरसरूपिणी स्वात्मानन्दविभूता ब्रह्माद्यानन्दसन्तति परा प्रत्यक्षते रूपा पश्यन्ति परदेवता मध्यमा वैखरी रूपा भक्तमानसहंसिका कामेश्वरा प्राणनाडी कृतज्ञा कामपूजिता शृङ्गारसम्पूर्णा जया जालन्धरसिता ओड्यानपीठनिलया बिन्दुमण्डलवासिनी रहोयागा क्रमाराध्या रहस्तर्पणतर्पिता सद्या प्रसादिनी विश्वसाक्षिणी साक्षिवर्जिता षडङ्गदेवतायुक्ता षाड्गुण्या परिपूरिता नित्यक्लिन्ना निरुपमा निर्वाणा सुखदायिनी नित्यषोडशिकारूपा श्रीकण्ठाब्दा शरीरिणी प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी मूला प्रकृतिरव्यक्ता व्यक्त्या व्यक्त्यासरूपिणी व्यापिनी विविधाकारा विद्या विद्यासरूपिणी महाकामेश नयना कुमुदाह्लादकौमुदी भक्तहर्तरमोभेदा भानुमद्भानुसन्तति शिवदूती शिवाराध्या शिवमूर्ति शिवङ्करी शिवप्रिया शिवपरा शिष्टेष्टा शिष्टपूजिता अप्रमेया सप्रकाशा मनोवाचामगोचरा चिच्चक्तिसेवनारूपा जडशक्तिर्वडात्मिका गायत्री व्याहृति सन्ध्या द्विजमुन्दा निसेविता तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता निःसीमा नित्ययौवनामदशालिनी मदगूर्णितरक्ताक्षी मदपाटलगण्डभू चन्दनाद्रवदिग्धाङ्गी चाम्पेय कुसुमप्रिया कुशला कोमलाकारा कुरुकुल्ला कुलेश्वरी कुला कुण्डालया कौलमार्गा तत्परसेविता कुमारा गणनादाम्बा तुष्टि पुष्टिर्मति धृतिः शान्ति स्वस्तिमति कान्तिर्नन्दिनी विघ्ननाशिनी तेजोवती त्रिनयना लोलाक्षी कामरूपिणी मालिनी हंसिनी माता मलयाचलवासिनी सुमुखी नलिनी शुभ्रो शोभना सुरनायका कालकण्ठी कान्तिमती शोभिनी सूक्ष्मरूपिणी वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी विशुद्धचक्रनिलया रक्तवर्णा त्रिलोचना कण्ठवादी प्रहरणा वदनैका समन्विता पायसान्ना प्रियकस्त्वा पशुलोका भयङ्करी अमृतादि महाशक्ति समृद्धा डाकिनीश्वरी अनाहताब्जनिलया श्यामा भावदनद्वया दष्टोज्ज्वलक्षमालादि धरा रुधिरसंविदा कालरात्राधिशक्तौ सिद्धौदनप्रिया महावीरेन्द्रवरदा डाकिन्यम्बा स्वरूपिणी मणिपुराब्जनिलया वदनत्रय संयुता वज्रानिकायुधोपेता डामर्यादिभिरावृता रक्तवर्णा मांसनिष्ठा गुडान्ना प्रीतमानसा समस्तभक्तसुखदा लाकिन्यम्बा स्वरूपिणी स्वादिष्टानाम्बुजगता चतुर्वक्ता मनोहरा शूलाध्यायुधसम्पन्ना पीतवर्णातिगर्विता मेधोनिष्ठा मधुप्रीता बन्दिन्यादिसमन्विता दद्यन्नाशक्तहृदया डाकिनी रूपधारिणी मूलाधाराम्बुजारूढा पञ्चवक्त्रास्य संस्थिता अङ्कुशादि प्रहरणा वरदादि निषेविता मुग्धोदना सप्तचित्ता साकिन्याम्बा स्वरूपिणी आज्ञाचक्राब्जनिलया शुक्लवर्णा षडानना मज्जा संस्था हंसवती मुख्यशक्ति समन्विता हरिद्राणैकरसिका हाकिनी रूपधारिणी सहस्रदल पद्मस्था सर्ववर्णोपशोभिता सर्वायुधधरा शुक्ला संस्थिता सर्वतोमुखी सर्वधना प्रीतचित्ता याकिन्यम्बा स्वरूपिणी स्वाहा स्वदा मतिर्मेधा श्रुति स्मृतिरनुत्तमा पुण्यकीर्ति पुण्यलभ्या पुण्यश्रवणकीर्तना कुलोमदर्पिता बन्धमोचने बन्धुरालका विमर्शरूपिणी विद्या वेदादि जगत्प्रसु सर्वव्याधि प्रशमनी सर्वमृत्युनिवारिणी। अग्रगण्या चिन्त्यरूपा कलिकल्मषनाशिनी कात्यायनी कालहन्त्री कमलाक्षा निषेविता ताम्बूला पूरिता मुखे दाडिमी कुसुमप्रभा मृगाक्षी मोहिनी मुख्या मृडानी मित्ररूपिणी नित्यतृप्ता भक्तनिधि निरन्तरी निखिलेश्वरी मैत्रादिवासनालभ्या महाप्रलयसाक्षिणी।